शिवाष्टोत्तरशतनामपूजा ॐ नमः शिवाय ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः कपवर्धिने नमः ॐ नीललोपिताय नमः ॐ शङ्कराय नमः ॐ शूलपानवे नमः ॐ काट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शशिविष्टाय नमः ॐ अम्बिकानादाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भावाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामराय नमः ॐ अन्धकासुरवन्दनाय नमः ॐ अन्धकासुरसुदनाय नमः ॐ गङ्गाधराय नमः ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपनिधये नमः ॐ भीमाय नमः ॐ परुषहस्ताय नमः ॐ मृगपानये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषङ्काय नमः ॐ वृषभारुडाय नमः ॐ भस्मोद्दिलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ सर्वमायाय नमः त्रयामूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मवे नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अविषे नमः ॐ यज्ञमायाय नमः ॐ सोमाय नमः ॐ पञ्चव्रक्ताय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनादाय नमः ॐ प्रजापतये नमः ॐ हिरण्यपतये नमः ॐ दुर्दाशाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनगाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भार्गाय नमः ॐ गिरिद्वन्विन्ये नमः ॐ गिरिप्रियाय नमः ॐ तिवासये नमः ॐ पुरारतये नमः ॐ भगवते नमः ॐ प्रमादीपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्विवासिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः